वाहनजके षष्ठी संवत्सराणां मध्ये श्रीमतु श्रीशके संवत्सरे परमेश्वर मम मनदेवता कुलदेवता आत्मदेवता आराध्य देवता श्री गुरु शंभुलिंगेश्वर स्वामिनः प्रीत्यर्थं मम ग्रामस्य श्री महादेश्वर स्वामिनः जात्रा महोत्सव निमित्तेन मम स्वगृहे श्रेष्ठ पितृ मातृ देवता पूजा प्रयुक्तेन श्री गुरु सम्मुखेन इष्टलिंग देवता शक्ति रुद्राभिषेक उत्तर महामंगल गुरुदेवता पादपूजा अहम आचरिष्ये तदंग मम गृहस्य सदाकाल विजय अभय आयुः आरोग्य ऐश्वर्य वस्तु वाहन सदाकाल सकल इष्टार्थ फल श्री गुरु इष्टलिंग देवता पूजा अहम आचरिष्ये ओम इति संकल्प्य ओम मुद्दस्त ब्रह्मणस्तुते देवायन्तस्वे महे उपप्रयन्तामरतस्वदानवः प्राशर्भवचचा प्रेतुर्ब्रह्मणस्पते एतो सोनृता अच्छा वीरं नर्यं पङ्क्तिरा आदसं देवायज्ञं मयं पुनः वासशिखरे रम्ये शङ्करशिवालये तत्प्रमोदन्ते तन्मे शिवसङ्कल्पमत्ता देवयज्ञमा सवितः प्रसवे अश्विनो अर्भावभ्यां प्रोत्मा अस्ताभ्यामादरे वैदाहारिब्रह्मणो वेदानमृतेनामृताङ्कुरे ब्रह्मच आयुर्कीर्तिं प्रजां ददामि पितर्मरुतां संनमे मानः सूर्यस्य चन्द्रजो आयुजोता विश्वात्मने नमस्तुभ्यं शम्भवे सर्वजिष्णवे वादत्ते विरुद्धशं तमे वेचसं इमा आशीयवे जयेभिः अस्मद्वेषो आवितरम्यं मायमे वाचातयस्वा विशोचेः भवानी शंकर स्वामी नमः श्री गुरु शंभुलिंगेश्वर स्वामी नमः आप्यायस्व समेतुते विश्वतस्व मरुत्ययं भवाभाजस्यसंगते क्षीरेण स्थापयामि ईशानमन्त्रेण शुद्धालकेन स्थापयामि आकादिशं रेष्णोदश्वस्य वाजिनः स्वरापीनामकाकरत्प्रणयोगं चिदादिशतो स्वामी नमः सुमना असत अद्यवाददनि भक्तामृतमा दैव्यो विजगायं च सर्वान् जम्बयन् सर्वाश्च यातुदान्यः अथव्यस्ताम्रा अर्णवदमब्रह्ममङ्गलः क्षेमाकं रुद्राभितो दिक्षः रजो वैजागम्ये ढयेमः विश्वभूतानि सदृष्टां मृडयातिनः अग्नेरग्रेवाय साग्राज्याय मेणुजे येहस्य सत्त्वानोऽहं तेभ्यो करं नमः तमैषवः सत्यदनस्त्वगं सहस्राक्षशनेषु शल्यो बाणवागम्मथा अनेजन्नस्ते तव आवरज्यानि जङ्गले दुष्टमहस्ते बभूवतेतनः तयात्मान् विश्वदत्वामयज्ञया परिभुजास्ते हस्त्वायुधायानातताय दृष्टमे वाभ्यामदने नमः वाभ्यां तव तन्महे
तन्वनायेति तस्मान् दृणक्तु विश्वतः आयायिषुरिस्तवारे अस्मन्निदयिनं शम्भवे नमः ते हस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रेवदाय च जोरेवदाय च नमो अन्त्रे च हरियते च नमो वृक्षेभ्यो अर्केशेभ्यो नमः ताराय नमः शम्भवे जामयो भवे च नमः शङ्कराय जामयस्कराय च नमः शिवाय च शिवधराय च तेज्याय च कुल्याय च नमः पार्याय च वार्याय च नमः सतरणाय च तरणाय च नमः आदर्याय च लाभ्याय च नमः शक्ताय च प्रेम्याय च नमः श्रीहत्याय च प्रवाच्याय च ब्रह्मचं यजामहे सुगन्धिं पुष्टिवर्धनम् ओर्वारकमिव वन्दनाम् अध्यात्मक्षेयमामृतात् रुद्रयोऽग्न्यवौषधीषु रुद्र विश्वभुवनावेशतस्मै रुद्राय नमोऽस्तु ये सहस्रमैदं भाजामध्यामृत्याय अन्तवेदारिघ्नस्य मायया सर्वानवेदामः मृत्यवे स्वाहा मृत्यवे स्वाहा नमः भगवते रुद्राय शम्भवे मृत्युर्मे पाहि सदा शिव मृत्युं नश्यत आयुर्वर्धत अग्ना विष्णुस्सजोषसे मा वर्धन्तु वाङ्गिरः विरागदं वाजद्धमे व्रतमच्च मे प्रयतच्च मे प्रतिदिच्च मे भेदच्च मे घृतच्च मे स्वरच्च मे स्वागच्च मे श्रावच्च मे श्रुतिच्च मे स्वादिच्च मे धवच्च मे प्राणच्च मे पानः व्यानश्च मे सुच्च मे चित्तं च महादीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे स्वापनं च मे दक्कं च मे बलं च भोजश्च मे साच्च मे आयुश्च मे जला च मे आकाश मे धनश्च मे जन्म च मे वनम च मे अङ्गानि च मे हस्तानि च मे परागं च मे शरीराणि च मे ज्येष्ठं च महाधिपत्यं च मे मन्यश्च वंशं च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे मनसच्च मे भद्रं च मे श्रेयश्च मे वसच्च मे यशश्च मे मगच्च मे द्रविणं च मे यन्ता च मे दत्ता च मे क्षेमश्च मे धृतञ्च मे वित्तं च महश्च मे संविश्च मे ज्ञातं च मे सुश्च मे प्रसूच मे सेदं च मे लयश्च मर्दं च मे अमृतं च मे क्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायत्वं च मे नमित्रं च मे अपयं च मे सुखं च मे जैनं च मे शोचा च मे सुदिनं च मे मनोरज्ञनिर्बृहस्पतिरुक्तामदानिशं च विश्वा देवासो ओक्तवाचः पृथिवी मातर्मामायं सर्वमतमनिष्ये मुदुनिष्ये मुदवक्ष्यामि मुदवदिष्यामि मुदवदिं देवेभ्यो वाचमध्यादनं च श्रेण्यामनच्चे बेद्धम्मा देवा आवन्तो माये विदनानवदन्तो शान्ति शान्ति शान्तिः सहस्रशीर्षः पुरुषः सहस्राजा सहस्रभारा विश्वतो ऋत्वा अत्यभिश्चद्दजाङ्गलम् वेदकं सर्वं यद्भूतं यच्च भव्यं शेषणः यदन्नेनातिरातिर्यस्य महिमा अगोधायाकं च भोर्जः पुनः सदा विश्वं मिन्द्रामदा तस्माद्विराजजायत अधिपौरुषः सजाता अत्यरिक्तधा भूमिगतो पुरः यत्पुरुषेण यज्ञमतन्वत वसन्तो अस्याति राज्यं रद्धवेः सप्तास्यादं परिणयः सप्तः समिरकृताः देवा यज्ञं तन्वाना तत्पुरुषं पशुं तं यज्ञं परिषे प्रोक्षन्ना पुरुषं जातमग्रतः येन देवा अयजन्ता ऋषयश्च ये तस्मात् यज्ञस्सर्ववतः तस्सामानि जज्ञिरे छन्दागं यज्ञे तस्मात् जाता जावयः यत्पुरुषं यददा कल्पयन् वरन्त्यमस्य भावः ओरोपादा उच्यते ब्राह्मणाद्यमकमासेत राजन्यकृतः
तथा लोकागम कल्पयन्ना वेदाहमेतं पुरुषं महान्तं आदित्यवर्णं तमसत्तभाने सर्वाणि रूपाणि विचित्रवीरः नामानि गत्वा वदनिदात्ते पुरस्ताद्यमदाचहार एवं विद्वान् अमृतैः भवति पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः सर्वाणि प्रथमान्यासन्न अनाकं महिमानस्य दन्ते यत्त्वपूर्वे साध्यासन्न देवाः सम्भवतप्रधर्मेरसश्च विश्वकर्मणः समवर्तदारे त्वष्टविदद्रूपमेति तत्पुरुषस्य विक्रमाघानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसत्सभाय सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा नगन्यदात्ते पुरस्ताद्यमुदा जहार एवं विद्वान् अमृतैः भवति नान्यः पन्थायनाय विद्यते यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्न अनाकं महिमानस्य दन्ते यत्त्वपूर्वे साध्यासन्ति देवाः सम्भोधप्रधर्मेरसश्च विश्वकर्मणः समवर्तदारे त्वष्टविदद्रूपमेति तत्पुरुषस्य विश्वमाघानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसत्सभारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विभञ्जदात्ते प्रस्ताद्यमुदा जहार चक्रप्रविद्धामयज्जलस्रः एवं विद्वान् अमृतैः भवति नान्यपन्था विद्यते यनाय प्रतिष्ठन्ति गर्भे अन्तः अजायमानो भवया विजायते परिजानन्ति परिकेन पदमिच्छन्ति वेदसः देवेभ्यो आतपते यो देवानां पुरोहितवा पूर्वो यो देवेभ्यो जातः नमोकाय ब्रह्मय ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन्न दैवं ब्राह्मणो विद्यात् तस्य देवा असन्मज इष्ठते लक्ष्मीश्च पत्न्यो आहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ यात्तम् अहं मनिजान सर्वं मनिषाण ॐ तच्चयोरार्णीमः गातुं यज्ञाय गातुं यज्ञवदय स्वस्तिरस्तु नः सद्धिर्मानुजेभ्यः ऊर्ध्वन्ति गातुभेषजम् छन्दात् सद्भिवदय चतुष्पदे अनाभवत हनो भनक्ता सह वीर्यं करवावहै तेजस्विनामधीतमस्तु मा विद्विजावहै असतो मा सद्गमया तमसो मा ज्योतिर्गमया ज्योर्मा अमृतं गमया ॐ शान्ति शान्ति शान्तिः सर्वशान्तिरस्तु जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि भवन्तु भवन्तु कल्पितमासनम् दिव्याम्बरं नानारत्नविभूषितं प्रकमलं मोदायितं चन्दनं जाजेचम्बकबिल्वमद्भरजितं पुष्पं च रूपं ददा कल्पितं गृह्यता सौवर्णेन वरत्नकण्डरचिते पात्रे घृतं पायसम् सत्यं पञ्चपयोदयतं ब्रह्माबलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरकण्डोज्ज्वलम् विरचितं भक्षां प्रभोस्वेवरो छत्रं चामरयोर्व्यजनकं चादर्शकं निर्मलं वीणाभिर्मृदङ्गकाहलकलायेतं च रस्यं तथा स्तोत्राङ्गप्रणतिस्तुतिर्बहुविधा एतत्समस्तं मया सर्वेण समर्पितं तव विभो पूजां गृहाण प्रभो आत्मात्मं गिरिजामदे सहचरा प्राणाचरेरङ्गम् पूजा देवि
विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारपदया प्रदक्षिणविधिः स्तोत्राणि सर्वाञ्जरा कर्म करोमि दर्शनखिलं शम्भो तव आराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसंभावरारम् इविदं वा सर्ववेदच्च वेद जय जय करुणाब्जे श्रीमहादेव शम्भो श्रीमहादेव शम्भो ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभाषितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् देवमुनिप्रवरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गं रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोत्परिवेक्षितलिङ्गं सर्वसमोद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कनकमहामणिभूषितलिङ्गं फणिपतिवेक्षणशोभितलिङ्गं दिनकरयज्ञविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजारसुशोभितलिङ्गं सञ्चितपापविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् देवगणबलिसेवितलिङ्गं भावै भक्तिविरेवचलिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजारसुशोभितलिङ्गं सञ्चितपापविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोत्परिवेष्टितलिङ्गं सर्वसमोद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परमपरं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् लिङ्गाष्टकमिदं पुण्यं यः पठे शिवसन्निधौ शिवलोकमहाप्नोति शिवेन सह मोदते ओम शिवाय नमः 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 ओम शिवाय धन्वने नमः ओम शिवाय नमः ओम शिवाय नमः ओम शिवाय नमः ओम शिवाय नमः ओम कमलाय नमः ओम शिवाय नमः ओम शिवाय नमः ओम शिवाय नमः
विग्रहाय नमः ओम शिवाय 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 नमः ओम ईश्वराय नमः ओम शिवाय लिंगाय नमः ओम शिवाय नमः ओम शिवाय नमः ओम शिवाय लिंगाय नमः ओम शिवाय लिंगाय नमः ओम शिवाय लिंगाय नमः ओम शिवाय लिंगाय नमः ओम शिवाय नमः ओम शिवाय शंभुलिंगेश्वराय नमः ओम शिवाय ज्ञानपूर्णं जगज्योते ಯಾರ ಗಲಾಟೆ ಮಾಡಬಾರ್ದು. ಅಂಜಲಿ ನನ್ನ ಅಂಬಲಿ ನಾನೇಕೆ ಅಂಜಲಿ ನೀ ನನ್ನ ಅಂಬಲಿ ನೀಡು ಜೀವ ನೀಡದಿರು ಜೀವ ಭಾಗವದು ಎನ್ನ ಕಾಯ ಭಾಗವದು ಎನ್ನ ಕಾಯ ಬಂಗಾರ ಕೃತಕ ಬಂಗಾರ ಕ್ಷಣಿಕ ಶೃಂಗಾರ ಕೃತಕ ಬಂಗಾರ ಕ್ಷಣಿಕ ಬಾಳಲ್ಲಿ ಬಡಿಗ ಬ್ರಹ್ಮಸ್ಮೈ ಬ್ರಹ್ಮಜ ಬ್ರಹ್ಮಚ ಆಯು ಕೀರ್ತಿಂ ಪ್ರಜಾಂ ದದೋಃ